श्रीलक्ष्मीगायत्रीमन्त्रस्तुति श्रीलक्ष्मीकल्याणी कमला कमलालया पद्मा मामकचेतः सद्मनी हृत्पद्मे वसतु विष्णुना साकम् तत्सदों श्रीमितिपदैश्चतुर्भिश्चतुरागमै चतुर्मुखस्तुता मह्यमिन्दिरेष्ठं प्रयच्छतु सच्चित्सुकत्रयी सर्वपुण्यफलात्मिका सर्वेश महिषी मह्यमिन्दिरेष्ठं प्रयच्छतु विद्या वेदान्तसिद्धान्ताविवेचनविचारजा विष्णुस्वरूपिणी मह्यमिन्दिरेष्ठं प्रयच्छतु तुरीयाद्वैतविज्ञानसिद्धिसत्तास्वरूपिणी सर्वतत्त्वमयी मह्यमिन्दिरेष्ठं प्रयच्छतु वरदा भोजदरा प्रयच्छतु वरदाभयधाम्भोजदरा पाणिजतुष्टया वागीशजननीचक्कैपूयकैपूर्णकुम्भकैपूतदेहिभिः मुनिर्भिर्भाविता मह्यमिन्दिरेष्ठम् प्रयच्छतु नित्यक्षरमुपासन्तो यत्प्रसादेन सन्ततिम् कुलस्य प्राप् मृयुर्मह्यमिन्दिरेष्ठम् प्रयच्छतु यन्त्रमन्त्रक्रिया सिद्धिरूपा सर्वसुखात्मिका यजनादिमयी मह्यमिन्दिरेष्ठम् प्रयच्छतु भगवत्यच्युते विष्णावनन्ते नित्यवासिनी भगवत्यमाला मह्यमिन्दिरेष्ठम् प्रयच्छतु गोविप्रवेदसूर्याग्निगङ्गाबिल्वसुवर्णगा सालग्राममयी मह्यमिन्दिरेष्ठं प्रयच्छतु देवतादेवतानां च क्षीरसागरसम्भवा कल्याणी भार्गवी मह्यमिन्दिरेष्ठं प्रयच्छतु वक्तियो वच सानित्यं सत्यमेव न चानृतं तस्मिन् तस्मिन्नमते मह्यमिन्दिरेष्ठं प्रयच्छतु समन्तकादिमणयो यत्प्रसादांशकांशका अनन्तविभवा मह्यमिन्दिरेष्ठम् प्रयच्छतु धीराणाम् व्यासवाल्मीकिपूर्वाणाम् वाचकम् तपः यत्प्राप्तिफलकम् मह्यमिन्दिरेष्ठम् प्रयच्छतु महानुभावैर्मुनिभिः महाभागैस्तपस्विभिः आराध्यप्रार्थिता मह्यमिन्दिरेष्ठम् प्रयच्छतु हिमाचलसुता वाणी सख्यसौभाग्यलक्षणा या मूलाप्रकृतिर्मह्यमिन्दिरेष्ठम् प्रयच्छतु धिया भक्त्या या वाचा तपः शौचक्रियार्जवै सद्भिः समर्चिता प्रयच्छतु योगेण कर्मणा भक्त्या श्रद्धया श्रीसमाप्यते सत्यशौच परैर्मह्यमिन्दिरेष्ठं प्रयच्छतु योगक्षेमौ सुखादीनां पुण्यजानां निजार्थिने ददाति दयया प्रयच्छतु। न शरीराणि चेतांसीकरणानि सुखानि च यदधीनानि सा मह्यमिन्दिरेष्ठम् प्रयच्छतु प्रज्ञामायुर्बलम् वित्तम् प्रजामारोग्यमीशताम् यशः पुण्यम् सुखम् मह्यमिन्दिरेष्ठम् प्रयच्छतु तोरादिव्यालरोगार्णग्रहपीडानिवारिणी अनीतीरभयम् मह्यमिन्दिरेष्ठम् प्रयच्छतु दयामाश्रितवात्सल्यम् दाक्षिण्यम् सत्यशीलताम् नित्यम् यावहते वहते मह्यमिन्दिरेष्ठम् प्रयच्छतु या देव्यव्याजकरुणा या जगज्जननी रमा स्वतन्त्रशक्तिर्या मह्यमिन्दिरेष्ठम् प्रयच्छतु ब्रह्मण्यसुब्रह्मण्योक्ताम् गायत्रक्षरसम्मिताम् इष्टसिद्धिर्भवेन्नित्यम् पठतामिन्दिरास्तुतिम् इति श्रीलक्ष्मीगायत्रीमन्त्रस्तुतिः